अम्बे अम्बिकें बालिकेन मानयते कश्चन सोसत्यशबकाः सुभद्रेकां गाम्भीरवासिनीं खड्गं चक्रगदेषु चापपरिघान् शूलं भुषुण्डीं शिरां शङ्खं संलदते करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य वाददशकां सेवे महाकालिकां यावस्तोषपिते हरो कमलजो हन्तुं मधुकैटभौ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ गुरवे नमः। सायं पूजनार्थे ध्यानम् आवाहनं समर्पयामि। चन्दनं त्वां गन्धर्वा अघनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान् यक्ष्माद्वमुच्यतु। चन्दनं समर्पयामि। अक्षन्नमे मदन्दयवप्रिया अधुगधु अस्तु घोदस्वभानो विपरानो विष्टोजामतेजोजान् विन्द्रते हरे अक्षदान् समर्पयामि। अहिरेव भोगै व्रजे देवाहुञ्जायाम् हेदिम्बरिबाधमानः हस्तकनो विषवान् विद्वान् पयोनान् पितवान् भूमान् भूमाकुजं परिपातु विश्वताः हरिद्रादि कुङ्कुमनाना परिमल सकल सौभाग्यद्रव्याणि समर्पयामि। सेवन्तिका बकुलचम्पकपाटलाब्जै पुन्नागजाति करवेरलसालपुष्पैः बिल्वप्रवाल तुलसीदलमालतीभिः त्वां पूजयामि जगदेश्वर मे प्रसीदु। ऋतुकालोद्भवपुष्पं समर्पयामि। सायङ्काले महानैवेद्यं निवेदयामि।